जगन्नाथ देवता अद्य जन्मोत्सवदिवसे वार्षिकोत्सव पूजाकर्मणि यथाशक्ति पूजार्चना हवनकर्मणि सङ्कल्पकाले भवन्तो टिक्के पानी गड़ेदियो। तथा च विष्णु गङ्गाद्याः पूर्णसहितमवाहयामि। पूर्णसहितम् अत्रागच्छत शुक्लाम्बरधर विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनमध्याये सर्वविघ्नं प्रशान्तये हृदे सकलकल्याणं भाजनं चक्रजायते पुरुषोत्तमदनित्यः व्रजामि। शरणं हरिसङ्गचकृदापाणिवरकाण्डयास्त्रगोविन्दं पुण्डरीकाक्षरक्षमां शरणाङ्गत विष्णुभ्यः पुण्यहनि विशिष्टभूप्रदेशे मासोस्तमे मासे मध्यः वैशाखमासि कृष्णे पक्षे नवम्यां तिथौ वासरस्तु भार्गववासरे यथाः उत्तराषाढ देवनक्षत्रे भास्करे मकराचन्द्रमसि ठीक है। एवं यथार्थमावस्थित भूमादिग्रहयोगलग्नकरणं प्रथमकांसकेषु पूर्वोक्तविधिविशेषायां च शुभपूर्णतिथौ मुद्गलस्य पुत्राय श्रीमान् अशोकदासुभागी कश्यपादिननागोत्रे एतत् सर्वेषां वैद्युत्य विभागीय कर्मचारिणां मध्ये भगवतः ब्रह्मा।